धारे स्थिरोऽसि नित्यम् योगिनो ध्यायन्ति नित्यम् ब्रह्मात्मा विष्णुत्वं रुद्रत्वमिन्द्रत्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वम् बाहुभ्यां तव धर्मने नमो गिरिसायपृष्ठाय च नमो ह्रस्वाय च वामनाय च नमो वृद्धाय वृद्धने च आशवे च धिराय च शीघ्राय च शीघ्राय ऊर्याय च अवस्तव्याय च नमो सिमभ्यो नक्तञ्जर प्रकृतानां मदये नमः नम ईषमभ्यो धन्वाविभ्यश्च वो नमः नम आगच्छद्भ्यो मध्यमाय चापकल्पाय च स्वभ्याय प्रतिर्याय च नमोर्वर्याय खल्याय च नमो वण्याय ऋक्ष्याय च नम आशोषेनाय चाश्रिताय च नमोवर्मिणे च वरोधिने च नम श्रोताश्रुतेनाय च भगवान्।